सभी मित्रों का अभिनंदन और स्वागत। आइए हम संस्कृत का महत्व जानते हैं। भारतीय दर्शनस्य धर्मस्य संस्कृतेश्च भाषारूपेण संस्कृतस्य महत्व निर्वचनीयमस्ति। बौद्धिक भावात्मक आध्यात्मिक कलात्मक निष्पत्तेः स्रोतः निरन्तरधाराः संस्कृतभाषा सामान्यजनजीवनस्य अन्तर्वाहिनी वर्तते। विश्वस्य प्राचीनतमा भाषा भारतस्य अमूल्यनिधिश्च भवति। आर्यभाषाणां जननी आर्येतरभाषाणां पोषिणी च भवति। अस्याः महत्त्वमेकं विशदीकर्तुं शक्यते। सर्वप्रथमम् ऐतिहासिकमहत्त्वं। संस्कृतभाषायाः साहित्ये प्राचीन इतिहासः सन्निहितो वर्तते। वेदेभ्यः प्राचीनार्यजातीनां सभ्यता संस्कृति धर्मः राजनीतिः इतिहासश्च ज्ञायते। पुराणेषु उपनिषत्सु रामायणे महाभारते महाकाव्येषु बौद्धानां त्रिपिटकसाहित्ये जैनानां मार्ससाहित्ये च भारतस्य प्राचीनेतिहासः विद्यते। कौटिल्यस्य अर्थशास्त्रे मनुस्मृतौ याज्ञवल्क्यस्मृतौ च तत्कालीनसमाजस्य इतिहासः उपलभ्यते। विद्यमानानां तथ्यानाम् आधारेण लिखित इतिहासः कल्पनामिश्रितो न भवति। कलहणस्य राजतरङ्गिणी बाणस्य हर्षचरितं बिलहणस्य विक्रमाङ्गदेवचरितम् इत्यादिभ्यः इतिहासग्रन्थेभ्यः प्राचीनभारतस्य सामाजिकं राजनैतिकञ्च जीवनं ज्ञायते। सांस्कृतिक महत्त्वं। भारतीयसंस्कृतेः स्रोतः संस्कृतभाषा भवति। अस्माकं सभ्यता संस्कृतिश्च वेदेभ्यः स्मृतिभ्यः पुराणेभ्यः निःसृताः भवति। संस्कृतभाषायाः माध्यमेन भारतीयसंस्कृतिः अनुचानाः वर्तते। नामकरणम् उपनयनं पाणिग्रहणमित्यादि संस्काराः संस्कृतभाषायाम् एव क्रियन्ते। देवपूजा हवनं यज्ञः इत्यादयः सर्वे संस्कृतभाषामाध्यमेन एव क्रियन्ते। उच्चदार्शनिकविचाराः आध्यात्मिकज्ञानं नैतिकता च संस्कृते समाविष्टाः सन्ति। संस्कृतायोगस्य प्रतिवेदने लिखितं यत् भारतीयसभ्यता वैदिककाले जनिं लब्ध्वा प्रायः 400 वर्षाणि यावत् संस्कृतद्वारेव स्वाभिव्यक्तिं करोति इति। एषा संस्कृतिः नैतिकतायाः प्राधान्यं मानवीयव्यक्तित्वस्य एकाग्रता सर्वशक्तिमती परमेश्वरे विश्वासः इत्यादि मौलिकसार्वभौमसिद्धान्तेषु आधारिता भवति। वर्तमानकालस्य आधारः भूतकाले भवति। भूतकालस्य परम्परा अस्मभ्येन अग्रे सर्तुं प्रेरणां ददाति। परम्पराणां विस्मरणेन समाजस्य संस्कृतिः विनश्यति। मूलं विना वृक्षस्य पत्राणि सरसानि न भवन्ति। तथैव अस्माकं संस्कृतिं सरसां विधातुं संस्कृतस्यावलम्बनम् आवश्यकम्। अस्माकं संस्कृतिः सभ्यता च संस्कृतग्रन्थेषु विद्यते। अतः सांस्कृतिकदृष्ट्या संस्कृतस्य महत्त्वम् अनिर्वचनीयं भवति। भाषाविषयकं महत्त्वं। संस्कृतं भारोपीयभाषापरिवारस्य प्रधाना भाषा भवति। यूनानी ईरानी इत्यादि देशीयभाषाणां संस्कृतेन साकं सम्बन्धो वर्तते। भारतीयाः आर्यभाषाः न केवलं संस्कृतात् उत्पन्नाः किन्तु संस्कृतशब्दैः साहित्येन च समृद्धाः सन्ति। दक्षिणभारतस्य द्राविडभाषा संस्कृतेन प्रभाविताः सन्ति। संस्कृतायोगस्य प्रतिवेदने लिखितं यत् आधुनिकार्यभाषाः संस्कृतात् उत्पन्नाः द्राविडभाषास्तावत् आदिमकालात् एव साहित्यिकप्रयोगे संस्कृतेन पोषिताः सन्ति इति। भाषाशास्त्रस्य उत्पत्तिरपि पाश्चात्यविदुषां संस्कृताध्ययनात् परमेव जाता।
संस्कृतः व्याकरणनियमाः तत्र सहायका अभवन्। अतः भाषाशास्त्रस्य अध्ययनायापि संस्कृतस्य महत्त्वं परिगणनीयं वर्तते। राष्ट्रीयमहत्त्वं भारतस्य एकता अखण्डता च संस्कृते निहिता वर्तते। भारते सत्स्वपि अनेकेषु बाह्यभेदेषु जनानां संस्कृतिः समाना वर्तते। कदाचित् जनाः साम्प्रदायिकता, प्रान्तीयता, भाषा इत्यादि विषयेषु कलहं कुर्वन्ति। ईर्ष्या, द्वेषः, घृणा इत्यादि दुर्भावनाः उत्पद्यन्ते। एतादृशपरिस्थितौ संस्कृतभाषायाः राष्ट्रीयं महत्त्वं सहायकं भवति। संस्कृतम् आर्यभाषाणां जननी, द्राविडभाषाणां पोषणी च वर्तते। संस्कृतं विघटनकारितत्वानां विस्मारणेन एकरूपतायाः स्मरणं कारयति। संस्कृतभाषायां विचक्षालनस्य क्षमता वर्तते। संस्कृतं स्वमाध्यमेन विभिन्नभाषाभाषिणः एकशृङ्खलायां बध्नाति। जनानां भेदभावान् विस्मार्य राष्ट्रहितस्य प्राधान्यं कल्पयति। भारतवर्षस्य भौगोलिकं चित्रं संस्कृतसाहित्ये वर्णितं जनानां मनः फलकात् प्रान्तीयभेदं मार्जयति। यथा वायुपुराणे उक्तम्, उत्तरं यत् समुद्रस्य हिमाद्रेश्चैव दक्षिणं वर्षं तद् भारतं नाम भारती यत्र सन्तति। एवं संस्कृतस्य राष्ट्रीयं महत्त्वम् अविस्मरणीयम् अस्ति। अन्तर्राष्ट्रीयमहत्त्वम् इदानीं जानामः। चरितानां तु वसुधैव कुटुम्बकम् इत्येतद् आदर्शं भारतीयाः प्राचीनकालाद् एव प्रदर्शयन्। समानमस्तु वो मनो यथा वः सुसहासति। देवस्य पश्य कार्यं न ममार न जिर्ह्यति। केवलागो भवति केवलादि। एकं सद्विप्रा बहुधा वदन्ति। सत्यमेव जयते नान्यर्थम्। तादृशाः उदात्ताः विचाराः सन्देशाश्च संस्कृतभाषायाम् उपलभ्यमानाः अस्माकम् अन्तर्राष्ट्रीयजीवनाय प्रेरयन्ति। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। इत्येतादृशी भावना न केवलं भारतीयानां कृते सीमिता वर्तते, किन्तु भारतीयाः सकलस्य विश्वस्य सुखं स्वास्थ्यं च इच्छन्ति। एषा प्रार्थना सौहार्दं, भ्रातृभावं, सहनशीलतां च शिक्षयति। जवाहरलालनेहरू महोदयः विशदयति यत् भारतस्य प्राचीनसंस्कृतिः अस्माकं सहनशीलतां, प्रेम, प्रातिवैशिकैः सह मैत्रीं च भवति। वर्तमानभारतस्य विदेशनीतौ एते एव नियमाः पञ्चशीलरूपं धरन्ति। अन्तर्राष्ट्रीय एवञ्च अन्तर्राष्ट्रीयक्षेत्रे अस्माकम् उदात्ताः प्राचीनादर्शाः कार्यान्विताः भवेयुः। एते उत्कृष्टविचाराः अस्माकम् अन्तर्राष्ट्रीयसहयोगाय उत्साहितान् कुर्वन्ति। शतं वर्गस्य केण्टुं वर्गस्य च भाषाणां भाषितारः जनाः मूलतः आर्यजातीयाः एव आसन्। एतद्वर्गीयाणां भाषाणां तुलनात्मकाध्ययनेन एतत् सिद्ध्यति। संस्कृतभाषा एतासु भाषासु प्रधानतमा भवति। अतः अस्याः भाषायाः माध्यमेन विदेशीयैः साकं सम्बन्धः सुगमः भवति। एवं संस्कृतस्य अन्तर्राष्ट्रीयं महत्त्वं व्यक्तं भवति। साहित्यं महत्त्वं, साहित्यिकं महत्त्वं। संस्कृतसाहित्यम् अतीव विस्तृतं भवति। वैदिकसंस्कृतेः काव्यरचनैव प्रधाना आसीत्, किन्तु लौकिकसंस्कृतेः गद्यं, पद्यं, नाटकम् इत्यादि विभिन्नप्रकाराः ध्वन्यलङ्कार गुणरित्यादि विषयैः सहिताः दर्शन, गणितज्योतिषेः, इतिहास, राजनीत्यादि विषयाः रचिताः अभवन्। भारतीयभाषासु संस्कृतसाहित्ये च न केवलं संस्कृतभाषायाः शब्दजालमेव अपितु संस्कृतसाहित्यस्य विचारधाराः, ध्वनन्त्यलङ्कारादयश्च अन्तर्भवति। संस्कृतसाहित्यस्य उत्कृष्टरचनाः विश्वविख्याताः सन्ति। कालिदासस्य अभिज्ञानशाकुन्तलं,
रघुवंशकुमारसम्भव मेघधूतः भवभूतेः उत्तररामचरितं भारवेः किरातार्जुनीयं माघस्य सुतबालवधं श्रीहर्षस्य नैषधं बाणस्य कादम्बरी इत्यादि ग्रन्थाः संस्कृतसाहित्यस्य अमूल्यरत्नः भवति। अनेके संस्कृतग्रन्थाः भारतीयभाषासु विदेशीयभाषासु च अनुदिताः सन्ति। एवं संस्कृतसाहित्यं विश्वसाहित्ये मूर्धन्यं स्थानं भजते। तथा च संस्कृतसाहित्यम् आधुनिकसाहित्यस्य प्रेरणास्रोतः भवति। कलात्मकमहत्त्वं प्राचीनभारते विज्ञानेन साकं कलानामपि उन्नतिः आसीत्। मूर्तिकलायां चित्रकलायां च भारतं विश्वविख्यातमासीत्। सिन्धुघाट्याः अवशेषेषु एतासां कलानाम् उन्नतेः प्रमाणानि विद्यन्ते। एतदतिरिक्ताः नाट्यकलाः अभिनयसामग्री वेशभूषा सङ्गीतं नृत्यम् इत्यादयः 64 कलाः संस्कृतग्रन्थेषु वर्णिताः उपलभ्यन्ते। अतः कलादृष्ट्या संस्कृतस्य महत्त्वम् अङ्गीकर्तव्यं भवति। वैज्ञानिकमहत्त्वं प्राचीने ऋषिभिः मुनिभिः पण्डितैश्च मानवजीवनं सुखमयं विधातुं स्वानुभवेन तपशक्त्या च सम्पादितं बहुविधं विज्ञानं संस्कृतभाषायै रचितमस्ति। मानवानां स्वास्थ्यस्य संरक्षणाय आयुषः वर्धनाय व्याधीनां निवारणाय च आयुर्वेदः नितराम् उपकारको वर्तते। गृहनिर्वहणाय वास्तुशास्त्रं यज्ञयागादीनां विवाहादीनां शुभकार्याणाम् अनुष्ठानाय मानवस्य भूतभविष्यद् वर्तमानानां ज्ञानाय च ज्योतिषशास्त्रम् उत्तमव्यक्तित्वस्य निर्वहणाय संस्काराणां प्रतिपादकं धर्मशास्त्रम् अर्थव्यवस्थायाः संरक्षणेन प्रजानां हितस्य परिरक्षणाय अर्थशास्त्रम् ऐहिकभोगानां प्रतिपादकं कामशास्त्रम् इत्यादीनि अनेकशास्त्राणि संस्कृतेन रचितानि उपलभ्यन्ते। बहूनि वैज्ञानिकतत्त्वानि भारतीयैः विद्वद्भिः इदं प्रथमतया प्रतिपादितानि लोके अपरिचितान्यैव सन्ति। गणितशास्त्रे शून्यं दशमाङ्कपद्धति पैस् इत्यस्य मूल्यं पैथागोरस् सिद्धान्तः वर्गमूलं घनमूलम् इत्यादयः बहवः सिद्धान्ताः प्राचीनभारतीयैः प्रतिपादिता अपि पाश्चात्यानाम् एव प्रतिभास्प्रसूता इति मन्यन्ते। आधुनिकैरधीयमानानि बहूनि शास्त्राणि नामान्तरेण संस्कृते दृश्यन्ते। यथा विमानशास्त्रं वनस्पतिशास्त्रं रसायनशास्त्रं धातुशास्त्रं शल्यचिकित्सा वृक्षायुर्वेद सामुद्रिकशास्त्रं शकुनशास्त्रं भूतचिकित्सा योगशास्त्रम् इत्यादीनि सन्ति। प्राचीने भारतीये कुशाग्रबुद्धिभिः सूक्ष्मचिन्तनेन सुष्ठु प्रतिपादितमेतद् विज्ञानं सार्वकालिकं सार्वभौमिकं सार्वजनीनं च अस्ति। संस्कृते सुरक्षितस्य एतस्य विज्ञानस्य अध्ययनं विना संस्कृतस्य वैज्ञानिकं महत्त्वं ज्ञातुं न शक्यते। संस्कृतस्य वैज्ञानिकं महत्त्वं प्रचारयितुम् आन्ध्रप्रदेशे तिरुपतिनगरे विद्यमाने राष्ट्रियसंस्कृतविद्यापीठे संस्कृतं विज्ञानं च इति कश्चन विभागः प्रवर्तते। स च संस्कृतविज्ञानग्रन्थेषु उपलभ्यमानान् अनेकान् अपूर्वविषयान् ग्रन्थरूपेण प्रकाशयति। भारते विदेशेषु च प्रदर्शनीः आयोजयति। आध्यात्मिकमहत्त्वं संस्कृतसाहित्ये प्रसिद्धानि 6 आस्तिकदर्शनानि सन्ति। सांख्ययोग न्याय वैशेषिक पूर्वमीमांसा उत्तरमीमांसा इत्येतानि प्राचीनभारतीयानां तत्त्वदर्शनानि विद्यन्ते। तथैव चार्वाक जैन बौद्धदर्शनानि नास्तिकानि सन्ति। उत्तरमीमांसैव वेदान्तशास्त्रं भवति। उपनिषदः ब्रह्मसूत्रं श्रीमद्भगवद्गीता इति 3 ग्रन्थाः प्रस्थानत्रयमिति उच्यते। वेदान्तशास्त्रस्य विभिन्नाः सिद्धान्ताः प्रमुखैः आचार्यैः प्रतिपादिताः द्वैतं द्वैतं द्विष्टाद्वैतं द्वैताद्वैतं शुद्धाद्वैतमिति व्यवहृताः वर्तन्ते। मानवजीवनस्य परमार्थं बोधयितुम् एते दार्शनिकग्रन्थाः प्रयतन्ते। आत्मतत्त्वस्य ज्ञानेन मनुष्यः जीवनस्य आत्यन्तिकं लक्ष्यं प्राप्तुं शक्यते। आध्यात्मज्ञानेन मानवः लौकिकं सुखं शाश्वतीं शान्तिं च अधिगच्छति। मनुष्यः स्वप्रकृत्यनुसारं कर्ममार्गं भक्तिमार्गं ज्ञानमार्गं वा आश्रित्य जननमरण जरा व्याधि रूप संसार बन्धनात् मुक्तो भवति। सर्वभूत समभावना सौहार्दयं स्नेह दया शान्ति इत्यादीनाम् उदात्तभावानाम् आत्मसात्करणेन मानवः आध्यात्मिकीं प्रगतिं साधयति। मानव मूल्यानां संरक्षणाय नैतिकविकासाय जगद्वित्तसाधनाय च आध्यात्मिकं ज्ञानं सम्प्रति नितराम् अपेक्षते। वेदाः पुराणानि काव्यानि च एतानि तत्त्वानि बोधयन्ति। मानवेषु ईर्ष्या द्वेषः
असूया शत्रुता अहंकार दुर्भिमानः असहिष्णुता पृश्यतः इत्यादीन् दुर्गुणान् निवार्य प्रेम परोपकारः क्षमा ब्रह्मचर्यम् अस्तेयम् अपरिग्रह धैर्य न्यायप्रियता शौचम् इन्द्रियनिग्रह इत्यादीन् उत्तमगुणान् उत्पादयितुम् आध्यात्मविद्या समर्था भवति। अतएव आध्यात्मविद्या विद्यानाम् इति श्रीमद्भगवद्गीतायाम् उक्तं मातृवत् परदारेषु परद्रव्येषु लोष्टवत् आत्मवत् सर्वभूतेषु यः पश्यति स पण्डितः इति आध्यात्मतत्त्वस्य सारः अस्मिन् श्लोके प्रतिपादितः। विश्वसङ्क्षेमं विश्वसौभ्रातृत्वं विश्वशान्तिं च सम्पादयितुम् आध्यात्मज्ञानं सर्वोत्तमं भवति। संस्कृतशिक्षणस्य एतद् उद्देश्यं सार्वजनीनं सार्वभौमिकं सार्वकालिकं च भवति इति निर्विवादम्। एतेन विवेचनेन स्पष्टं भवति यत् भारतीयसंस्कृतिः संस्कृतसाहित्ये सुरक्षिता अस्ति इति। संस्कृतभाषाद्वारा भारतस्य वास्तविकं स्वरूपं ज्ञातुं शक्यते। संस्कृतं भारतस्य अजस्रज्ञानधारा भवति। संस्कृतस्य प्राचीनवैभवस्य स्मरणमात्रेण नियोजनं नास्ति। वर्तमाने तस्य उचितं स्थानं दातव्यं। प्राचीनकाले एव पुनरपि भारतं लोके सर्वेषु क्षेत्रेषु सर्वेषु राष्ट्रेषु अग्रस्थानं प्राप्नुयात्। तदर्थं पुनः संस्कृतस्य उद्धाराय आवश्यकः प्रयत्नः कर्तव्यः। सर्वेभ्यः धन्यवादः।